कौसल्या सुप्रजा पूर्वसन्ध्या प्रवर्तते। उच्चैश्चूल गन्तव्यं देवमानियम्। उच्चैश्च उच्चैश्च गोविन्द उच्चैश्च गरत्वयम् उच्चैश्च कमलाकान्ता त्रैलोक्यं मङ्गलं गुरु। माता समस्त जगदां मधुकैलबारे भक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीशामिनि श्रीजनप्रियदानशीले श्रीवेङ्कटेशैले तव सुप्रभातम्। अद्यादि सप्तर्षयस्य मुपाश्यसन्त्य आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमच्चैदं प्रमम्म शेषाद्यशेखरविपो तव सुप्रभातम्। உன்மேல் நினைத்த யுகமுத்தம பஞ்சரஸ்தா பாத்தாவயிஷகதலீபல।